गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम ओम अतएव तस्मात् तदन्तिमवाक्यं यदि वाचाभिव्याहृतम् इत्यादि केवलमेव वाग्व्यवहरणादि तत् निरर्थकं न कथञ्चन भवेत्। तद् मूलमन्त्रः कः? सृष्टौ प्रवेशाय आत्मनश्चिन्ता। यदि चक्षुषा दृष्टं श्रोत्रेण श्रुतं यदि इन्द्रियाणि स्वकार्याणि कुर्यन्ति आत्मार्थमेव तर्हि कोऽहम् इति मन्त्रे तत् ईश्वरेण चिन्तितं। कोऽहम् इत्युक्ते किं मम स्थानं, किं मम प्रयोजनं। तेन किं मम प्रयोजनम् इति चिन्तया मम प्रयोजनार्थमेव एते कुर्वन्ति, एते तु स्वयं कर्तुं न शक्नुवन्ति। इन्द्रियाणि स्वयम् आत्मार्थं न जीवन्ति, मदर्थमेव जीवन्ति, तेषां जीवनं नास्ति। मद्विहाय मां विहाय तेषां जीवनमेव नास्ति इति तात्पर्यं। तदेव उच्यते यदि वाचाभिश्रुतम् इत्यादि केवलमेव वाग्व्यवहरणादि केवलं वागादयः स्वयं व्याहरन्ति, व्यापारं कुर्वन्ति, तन्निरर्थकं न कथञ्चन भवेत्। तत् निरर्थकं न कथञ्चन भवेत्। कुतः निरर्थकं न भवेदिति चेत् निरर्थकं न भवेत् चेत् तर्हि तस्य स्वामी कश्चन भवेत्। सङ्घातस्य अवयवानां स्वामी कश्चन भवेत्। कश्चन सत्येव तेषां व्यापाराः निरर्थका न भवन्ति। कश्चन स्वामी स्यात् चेत् तदैव सङ्घातस्य अवयवानां व्यापारः व्यर्थो न भवति। यदा कश्चन स्वामी स्यात् तदेव उच्यते अहं कश्चन स्वामी अस्मि, अत एव एतेषां व्यापाराः निरर्थका न भवन्ति इति। केवलमेव वाग्व्यवहाराणादि तन्निरर्थकं न कथञ्चन भवेत्। कुतः? तदर्थं दृष्टान्तः दीयते। यथा बलिस्तुत्यादि, तत्र यथा मयोक्तं तत् श्रीचरणैः प्रश्नचिह्नं दत्तं, तत्र तद्वत् शब्दार्थमेव प्रश्नचिह्नं दत्तं, न तु सर्वस्य केवलं तद्वत् इत्येतदेव। तदपि तद्वत् इति पुनः बलिस्तुत्यादिवत् इति, तत्र वत् इति द्विः भवति, पुनरुक्तिर्भवति इति तत्र प्रश्नचिह्नः दत्तः। अन्यतरेण अलम्। बलिस्तुत्यादिवत् तत्र वा भवेत् वत्, अत्र वा तद्वत् वा भवेत्। उभयोर्मध्ये अन्यतरः एव पर्याप्तः। अतएव बलिस्तुत्यादि एवमेव अहं गृह्णामि। बलिस्तुत्यादि तत्र वत् इति प्रत्ययं परित्यज्य बलिस्तुत्यादि पौरवन्द्यादिभिः प्रयुज्यमानं स्वाम्यर्थं सत् स्वामिनमन्तरेण न कथञ्चन निरर्थकं भवेत्। बलिस्तुत्यादि स्वाम्यर्थमेव यथा भवन्ति, स्वाम्यर्थमेव प्रयुज्यमानानि एतानि स्वामिनं विना व्यर्थं भवन्ति। व्यर्थं यथा न भवेत् इति उच्यते। व्यर्थं यथा न भवेत् तथा कश्चन स्वामी अस्ति इत्यर्थः। तथैव तद्वदेव तद्वत् अत्रापि वाग्व्याहरणादि निरर्थकं न कथञ्चन भवेत्। तद्वदेव वाग्व्यवहरणादि निरर्थकं न भवेत् स्वामिनं विना। स्वामी कः? आत्मा। आत्मनि सत्येव
आत्मनि सत्येव तत् सार्थकं भवति, नो चेत् निरर्थकं भवति। तस्मात् मया परेण, अन्तिमवाक्यं पठामि, तस्मात् मया परेण स्वामिना, परस्वामी, परः इत्युक्ते सङ्घातात् परः, सङ्घातात् परः इत्युक्ते सङ्घातस्य न अवयवः, सङ्घातस्य अवयवश्चेत् अवयवाः सर्वे अपि परार्थाः भवन्ति। अहमेव परः, मदर्थमेव सङ्घातो अस्ति। अत एव तस्मात् मया परेण स्वामिना, सङ्घातात् परेण, न तु सङ्घातस्य अन्तर्गतेन, सङ्घातात् परेण, स्वतन्त्रेण। पर इत्युक्ते स्वातन्त्र्यमेव। सङ्घातात् यो परः स स्वतन्त्रो भवति। सङ्घात अवयवाः परतन्त्रा भवन्ति। आत्मार्थं ते व्यापारं कुर्वन्ति। अत्र तु सङ्घातस्वामी तु आत्मार्थमेव भवति, न तु अन्यार्थम्। अत्र तस्मात् मया परेण स्वामिना अधिष्ठात्रा, अधिष्ठाता कः? तस्य अधिपतिः। अधिष्ठाता इत्युक्ते अधिपतिः, सङ्घातस्य अधिपतिः। कृताकृतफलसाक्षिभूतेन भोक्त्रा भवितव्यम्। अत एव मया स्वामिना भवितव्यम्। अहमेव एतस्य सङ्घातस्य स्वामी भवामि। तेन अयं सङ्घातः मदर्थं कार्यं कर्तुं शक्नुवन्ति। मद्विना तेषां व्यापाराः व्यर्थाः भविष्यन्ति। तथा न भवेयुः इति अहं तेषां स्वामी भूत्वा स्थातुमिच्छामि। अहं सङ्घातस्य स्वामी भूत्वा स्थातुमिच्छामि। मया परेण स्वामिना अधिष्ठात्रा कृताकृतफलसाक्षिभूतेन। कृतस्य अकृतस्य फलं, कृतस्य फलम् अकृतस्य फलं। कृतमित्युक्ते कर्तव्यत्यागः, कर्तव्यत्यागः न, अकर्तव्यस्य करणं कृतं भवति। निषिद्धस्य करणं, निषिद्धकर्माचरणस्य फलं कृतस्य फलम्। अकृतम् इत्युक्ते विहितकर्मणः अकरणस्य फलं। विहितकर्मणस्य अनाचरणं, विहितकर्मणः अननुष्ठानं, प्रतिषिद्धकर्मणः अनुष्ठानम्। एवं कृत अकृत उभयोः फलं, कृताकृतयोः फलं। कृतं किं? कृतं कर्म, अकृतं कर्म, उभयोः फलं, पुण्यं पापञ्च। कृतं किं? प्रतिषिद्धकर्म आचरितं चेत् तस्य फलम्। अकृतम् इत्युक्ते विहितं कर्म न कृतं चेत् तस्यापि फलम्। उभयोः फलस्य साक्षिभूतेन। अत्र साक्षी इत्युक्ते तस्मात् किञ्चित् अतिरिक्तः, न तु सर्वथा अभोक्ता। साक्षिभूतेन इति भोक्त्रा, उभयोः भोक्ता भवेत्, भवितव्यं। पुरस्यैव राज्ञा, यथा राजा भवति पुरस्य, तथा अहमपि पुरस्य राजवत् अहं भवामि। अहं साक्षी भूत्वा सङ्घातस्य साक्षी भूत्वा तिष्ठामि। मदर्थं सङ्घातस्य व्यापारो भवति। अहं चैतन्यभूत इति। अहं चैतन्यभूतः साक्षिभूतेन भोक्त्रा। अत्र तु भोक्ता नाम साक्षिरेव, वस्तुतः साक्षी, किन्तु अध्यारोपेण भोक्ता भवति। वस्तुतस्तु अहं साक्षी एव। साक्षी इत्युक्ते प्रकाशकः। साक्षी सर्वकर्मणां सङ्घातस्य वा प्रकाशकः, केवलं प्रकाशकः, न तु तत् तादात्म्येन भोक्ता। अस्तु, अनन्तरं भाष्यं पठामि। यदि नाम एतत् संहतकार्यस्य परार्थत्वं परम् अर्थिनं मां चेतनमन्तरेण भवेत्, पुरपौरकार्यमिव तत्स्वामिनम्, अथ कोऽहम्? तदेव किञ्चित् विशदयति। यदि नाम एतत् संहतकार्यस्य परार्थत्वं। कार्यमित्युक्ते कर्म, कार्यमित्युक्ते कर्म। संहतस्य कार्यं, संहतस्य कर्म यदि परार्थं चेत् तत् सत्यमेव। सर्वत्र
सङ्घातस्य कार्यं परार्थमेव भवति। परार्थम् इत्युक्ते चैतन्यात्मार्थं, तेषां जडत्वात् अचेतनत्वात्, सङ्घातावयवानाम् इन्द्रियमनसाम् अचेतनत्वात् चेतनं विना ते स्थातुं न शक्नुवन्ति। यदि नाम एतत् संहतकार्यस्य परार्थत्वं परम् अर्थिनं मां चेतनमन्तरेण भवेत्। परम् अर्थिनं मां चेतनम् अन्तरेण भवेत्। माम् अन्तरेण भवेत् परार्थत्वं परम् अर्थिनं माम् अन्तरेण कि द्वितीया विभक्ति भवति किम्? अत्र भाष्यकारः अन्तरेण इति पञ्चम्या इति जानामि। सो अन्तरेण इति तृतीया विभक्त्या भाष्यकारः प्रयुङ्क्ते। अर्थिनं माम् अन्तरेण भवेत्। अस्तु, द्वितीया विभक्तिरपि भवेदिति भाति। शङ्कराचार्याणां प्रयोगेन द्वितीया विभक्तिरपि अस्ति इति। अस्तु, परं कः? परं किं? तत् सङ्घातात् परः अहमेव आत्मा। सो परम् अर्थिनं मां चेतनमन्तरेण। परमित्युक्ते तत् सङ्घातात् परः। अर्थी इत्युक्ते स्वार्थी, आर्ति इत्युक्ते स्वार्थी, स्वतन्त्रः इत्यर्थः। मां चेतनमन्तरेण, मद्विना सङ्घातकार्यं यो परार्थं कार्यं स्वयं स्वार्थं न करोति। परार्थं यत् सङ्घातस्य कार्यं तत् मद्विना कथं भवति? मां चेतनमन्तरेण परम् अर्थिनं मां चेतनमन्तरेण भवेत्। यदि नाम तथा भवेत् तदा किं भवति? यदि परार्थं सत् सङ्घातः, तस्य व्यापारं यदि आत्मना विना स्वयमेव भवति तदा को दोषः? पुरपौरकार्यमिव तत्स्वामिनं। यथा पुरपौराणां कार्यं स्वामिनं विना पुरस्य पौराणां च कार्यं यथा भवति तथा यदि भवेत् तो को दोषः? अथ कोऽहं? स्वामिनं विना यदि कार्यं करोति तर्हि स्वामी किमर्थः इति। किं स्वरूपः? कोऽहम् इति मन्त्रपदं, तस्य भाष्यं, तस्य अर्थं भाष्यकारः विवृणोति। किं स्वरूपः? कस्य वा स्वामी? कोऽहम् इत्युक्ते कोऽहम् इत्युक्ते किं स्वरूपोऽस्मि? अहं स्वतन्त्रोऽस्मि अथवा अहमपि सङ्घातस्य अवयवोऽस्मि? यदि अहं स्वतन्त्रः तर्हि कस्य स्वामी अहम्? अत्र प्रश्नं करोति भाष्यकारः एव स्वयं। कस्य वा स्वामी अहं? यदि सङ्घातः स्वयं जीवति तर्हि कस्य स्वामी अहं भवामि? अहमेव स्वामी, मदर्थमेव सङ्घातः कार्यं करोति। किन्तु मद्विना कार्यं करोति चेत् अहं कस्य स्वामी? अहं स्वामी न भवामि किम्? अहं तु चैतन्यरूपः, चैतन्यरूपस्तु स्वामी भवत्येव। किं स्वरूपः? कस्य वा स्वामी? यद्यहं कार्यकरणसङ्घातम् अनुप्रविश्य वागाद्यभिव्याहृतादिफलं नोपलभेय। यदि अहं कार्यकरणसङ्घातं प्रविश्य कार्यकरणमित्युक्ते देहेन्द्रियादिसङ्घातं प्रविश्य वागादि इन्द्रियैः कृतकार्याणां फलम् अहं न गृह्णामि चेत् अहं कथं स्वामी भवामि? सङ्घातो वा किमर्थं व्यापारं कुर्यात्? सङ्घातः किमर्थं व्यापारं कुर्यात्? अहं वा कस्य स्वामी भवेयम्? अयं प्रश्नः उदितः। यदि अहं कार्यकरणसङ्घातम् अनुप्रविश्य वागादि अभिव्याहृतादि फलं नोपलभेय। उपलब्ध इत्युक्ते भोक्ता, उपलब्धिः इत्युक्ते तस्य उपभोगः इति उपलब्धिरुच्यते। यद्यपि उपलब्धिशब्दस्य अर्थः ज्ञानं,
किन्तु अत्र ज्ञानेन भोक्तापि उच्यते। यदि फलम् अहं न लभेय तर्हि तदा किं भवति? दोषो भवति। तद् दृष्टान्तः दीयते। राजा इव पुरमाविश्य अधिकृतपुरुषकृतादिलक्षणं। राजा अपि पुरमाविश्य इत्युक्ते पुरस्य स्वामी भूत्वा, राजा पुरस्य स्वामी भूत्वा पौराण अधिकृतपुरुषाः इत्युक्ते अधिकृतपुरुषाः इत्युक्ते किमुच्यते? तत्र पुरे कार्यकर्तारः भवन्ति खलु, सेवकाः, पुरसेवकाः, अधिकारिजनाः, परिवारः। अधिकारिजनः एव अधिकृतपुरुषाः। अधिकृतपुरुषाः इत्युक्ते तेर् आफीसर्स्, देर् वर्कर्स्, अधिकृतपुरुषाः। सो अधिकारिपुरुषाः। अधिकृतपुरुषाः अधिकृतम् इत्युक्ते ते अधिकारः दत्तः इति अधिकृतः उच्यते। अधिकारः दत्तः, राज्ञैव दत्तः। अधिकारः अस्मिन् स्थाने स्थित्वा तम् एतत् कार्यं कुरु। तत्तत् स्थानानि दत्वा तेभ्यः तत्तत् स्थानं दत्वा कार्याय प्रेरणा प्रेर्यते, प्रचोदयति। तत्तत् कार्यं कुरु, मदर्थम् एतत् कार्यं कुरु इति प्रचोदयति। एवं तत्तत् अधिकारिषु प्रवेशिताः, अधिकारे नियुक्ताः, तत्तत् अधिकारे नियुक्ताः अथवा अधिकृताः, तत्तत् अधिकारे स्वाधिकारे नियुक्ताः। एवं पुरमाविश्य अधिकृतपुरुषान् ಅಂದರೆ ತತ್ತತ್ अधिकारे नियोजिताः पुरुषाः, तेषां कृताकृतादिलक्षणं। कृताकृतादिरूपं पुण्यं वा पापं वा, प्रतिषेधकर्मणः आचरणं, विहितस्य च त्यागः। एतत् कर्म यदि राजा नोपलभते, राजा यथा उपलभते स्वाधिकृतपुरुषाणां कृताकृतलक्षणकर्मणां फलं यथा स्वयम् उपलभते, यदि अहमपि नोपलभेय, तत् पूर्वतनवाक्यं, यदि अहमपि फलं नोपलभेय, यदि अहं नोपलभेय तदा फलं किं? न कश्चित् माम् अयं सन् एवं रूप इत्यधिगच्छेत् विचारयेत्। तदा न कश्चन मां पृच्छति, सेवां करोति, न कश्चन माम् आदरेण सेवां न करोति। यदि राजवत् तेषां फलं न गृह्णामि, द्विविधं भवति कार्यं। तत्तत् कार्येषु नियोजयति, तैः कृतकार्यस्य फलं च अनुभवति। तत्तत् कार्येषु तत्तत् अधिकारिपुरुषान् नियोजयति, तत्तत् पुरुषान् विविधकार्येषु नियोजितपुरुषान् कार्ये नियोजयति, तैः कृतकर्मणां फलं च अनुभवति। यदि अहं न करोमि, न कश्चित् माम् अयं सन् एवं रूपः इत्यधिगच्छेत्, तदा इन्द्रियाणि स्वकार्यरूपसेवया, इन्द्रियाणि अथवा पौरजनाः ते अधिकृतपुरुषाः स्वकार्यरूपसेवया मां नाधिगच्छन्ति। मदर्थमेव मत्सेवारूपेणैव कार्यं कुर्वन्ति सामान्येन। किन्तु यदि न कुर्वन्ति चेत् माम् इन्द्रियरूपाः मां नाधिगच्छन्ति इत्युक्ते मत्सेवां न कुर्वन्ति। पृच्छन्ति, पृष्ट्वा कार्यं कुर्वन्ति। किं करोमि, पुनः किं करोमि, ततः किं करोमि इति पृष्ट्वा कार्यं कुर्वन्ति। न कश्चित् मां, यदि अहं स्वामी न भवामि, स्वामी भवनम् इत्युक्ते कर्मणि नियोजनं
तत् फलस्य उपभोगः। यदि अहं तान् कर्मणि न नियोजयामि, तैः कृतकर्मणां फलं नानुभवामि, तदा किं भवति? एते पौराः पुरस्वामिनं यथा अधिगच्छन्ति तथा एते मां नाधिगच्छेयुः, मां न पृच्छेयुः। राजा इव पुरमाविश्य अधिकृतपुरुषकृतादिलक्षणं तथा न कश्चित् माम् अधिगच्छेत् विचारयेत्। अधिगच्छेत् मीन्स् अधिगमः इत्युक्ते प्राप्तिः। मां नागच्छेयुः, मां न पृच्छेयुः। विचारणम् इत्युक्ते पृच्छा। न कश्चित् माम् अयं सन् एवं रूपश्च इत्यधिगच्छेत्। अयं राजा माम् अहम् अयं सन्, अयं सेवकः, अयमहं सेवकः, किं करवाणि, एतत् कर्तुम् इच्छामि इति सेवकः स्वामिनम् उपगम्य अधिगच्छति इत्युक्ते उपगच्छति। अधिगच्छति इत्यस्य अर्थः उपगच्छति। अधिगम्य इति उपगम्य। अधिगम्य मां पृच्छेत्, अहं चक्षुरिन्द्रियः, भवतः सेवकोऽस्मि, एवं रूपः इत्युक्ते अहं चक्षुरिन्द्रियमस्मि, एतत् कर्म कर्तुं समर्थः, किं करोमि न वा, किं कार्यं करोमि, कथं करोमि, स्वामिनः सेवारूपमेव कर्म करोति। अतएव अयं सन् एवं रूपः इति अधिगच्छेत् विचारयेत्। न कश्चन माम् उपगच्छति, न कश्चन मां विचारयति। विचारणम् इत्युक्ते सेवार्थम् आज्ञाप्राप्त्यर्थं विचारः। आज्ञाप्राप्त्यर्थं विचारः। अहमयं सेवकः, अहं चक्षुः, अहं श्रोत्रं, किमहं करोमि वा न वा इति स्वामिनं न उपगच्छेत्, स्वामिनं नोपगच्छेत्, न विचारयेत्। विचारण इति प्रश्न। न विचारयेत् न कश्चन। यदि अहं स्वामी न भवेमि, यदि अहं स्वामी न भवेयं, मम इन्द्रियाणि मनश्च माम् उपगम्य न पृच्छन्ति, न पृच्छेयुः, न विचारयेयुः। विपर्यये तु यदि माम् उपगम्य पृच्छेयुः, विपर्यय इत्युक्ते ऑन द कॉन्ट्ररी, तद्विरुद्धतया यदि माम् उपगम्य पृच्छेयुः, तर्हि अहं स्वामी भवामि, ते मम सेवका भवन्ति, तेषां कर्म मदर्थं भवति। विपर्यये तद्विरुद्धतया तु योऽयं वागाद्यभिव्याहृताति इदम् इति वेद स सन्वेदनरूपश्च इत्यधिगन्तव्योऽहं स्याम्। योऽयं वागाद्यभिव्याहृताति इदम् इति वेद सः सन्वेदरूपश्च वेदनरूपश्च अतएव विपर्यये तु तद्विरुद्धतया योऽयं वागाद्यभिव्याहृताति इदमिति वेद। वागादि इन्द्रियाणां तत्तत् कर्म इदं कर्म इति यो जानाति, यो इत्युक्ते साक्षी, यो साक्षी चैतन्य आत्मा तत्तत् इन्द्रियं जानाति, इन्द्रियव्यापारं जानाति, तस्य व्यापारस्य फलं जानाति। एतत्त्रयमपि अस्मत् स्पष्टार्थमेव उच्यते, किन्तु एतत्त्रयमपि एकमेव। इन्द्रियम्, इन्द्रियस्य व्यापारं, तस्य फलं च तत्त्रयमपि एकमेव। तत्र पृथक् विभजनम् अनपेक्षितम्। अत्र विभजनम् अनपेक्षितं। कुतः? त्रयमपि स्वामी एव जानाति। आत्मा, चैतन्यात्मा त्रयमपि जानाति। तत्रापि तर्कशास्त्रे मतभेदो अस्ति। इन्द्रियः तद्व्यापारः, एते द्वे पृथक् भवत किम्? अथवा एते द्वे अपि एकस्यैव नामनि?
तत्र तर्कशास्त्रे मतभेदो अस्ति। केचन मन्यन्ते इन्द्रियञ्च तद् व्यापारञ्च पृथगेव इति, केचन मन्यन्ते इन्द्रियं नाम व्यापार एव, व्यापारं विना इन्द्रियं न स्थातुं शक्नोति, अत एव व्यापारवदेव इन्द्रियं भवति, व्यापाररहितम् इन्द्रियं नाम न भवत्येव, व्यापारवदेव इन्द्रियं नाम इति केचन मन्यन्ते। तदा यदा इन्द्रियञ्च व्यापारञ्च उभे अपि एकत्वेन मन्यन्ते तदा एक एव। तस्य फलं किं? फलं कस्य जायते? स्वामिनः एव फलं जायते, इन्द्रियस्य फलं न जायते। इन्द्रियव्यापारस्य फलं स्वामिनेव उपलभते। अत एव अत्र पश्यति योऽयं साक्षिभूतः अहं वागादि अभिव्याहृताति इदमिति न वेद, इदमिति वेद। वागादि अभिव्याहृतादि, वागादीनां कर्म किम्? अभिव्याहरणं। वागादीनाम् अभिव्यापरणरूपव्यापारम् अयं व्यापारः इति यो वेद, यो इति कः? साक्षी। यो साक्षी वेद सः सन्, यो जानाति तादृशः सन्, सः इत्युक्ते तादृशः ಅಂದರೆ ಯಾರು ಈ ವಿಷಯಗಳನ್ನು ತಿಳ್ಕೊಳ್ತಾರೋ ಅಂಥವನು ನಾನಾಗಿ. ಸಿ ಒನ್ ಹೂ ನೋಸ್, ಒನ್ ಹೂ ಈಸ್ ಅವೇರ್ ಆಫ್ ದ ಇಂದ್ರಿಯ ವ್ಯಾಪಾರ, ಹ್ಯಾವಿಂಗ್ ಬಿಕಮ್ ದಟ್ ಜ್ಞಾತ ಸನ್, ಸನ್ ಮೀನ್ಸ್ ತದ್ಭೂತ್ವ. यो वागादिव्याहृति इति वेद जानाति तादृश अहं भूत्वा सः सन् वेदनरूपश्च। सः इत्युक्ते कः? वेदनरूपः। तत् इन्द्रियैः आनीतं ज्ञानं भवामि, ज्ञानस्य ज्ञाता भवामि। इन्द्रियैरानीतं, इन्द्रियैः कृतव्यापारं, व्यापारस्य फलम् अहमेव अनुभवामि। वेदनरूपः इत्युक्ते तत् अनुभवः, वेदनमित्रे अनुभवः। इन्द्रियैः आनीतं यद् वेदनं, तत् सेन्सेशन् आनीतं, तत् वेदनस्य च अनुभोक्ता अहं भवामि इति अधिगन्तव्योऽहं स्याम्। तस्य अधिगन्ता अहं भवामि इति अहम् अधिगन्ता भवामि। यदि न स्वीकरोमि, यदि अहमेव न स्वामी न भवामि, यदि अहं स्वामी न भवामि तदा किं भवति? अहं स्वामी न भवामि यदि अहं न स्वीकरोमि। यदि अहम् इन्द्रियव्यापाराणां फलं न स्वीकरोमि, अहं स्वामी न भवामि, ते च सेवकाः न भवन्ति। सेवकाः भवन्ति चेत् सेवकाः सेवां कुर्वन्त्येव, सेवां विना सेवकाः न भवन्ति। ते निरन्तरसेवनशीलाः भवन्ति। अत एव ते सेवनशीलाः भवन्ति, अहं तत् सेवाफलस्य भोक्ता भवामि। तदा उभयोः युज्यते, उभयोः परस्परसम्बन्धः युज्यते। अहं स्वामी भवामि, स च सङ्गातो भवति मम सेवकः। यदर्थमिदं संहतानां वागादीनाम् अभिव्याहृतादि, यदर्थम् इत्युक्ते यत् स्वाम्यर्थं, यथा स्तम्भकुड्यादीनां प्रासादादिसंहतानां सावयवैः असंहतपरार्थत्वं, यथा स्तम्भकुड्यादीनां, गृहमित्युक्ते गृहे किं भवति? येषु दिनेषु स्तम्भादयो न सन्त्येव। पूर्वकाले गृहनिर्माणे स्तम्भः अवश्यं भवति स्म, स्तम्भञ्च कुड्यञ्च। स्तम्भकुड्यादीनां प्रासादं जानासि? स्तम्भकुड्यादीनां प्रासादादिसंहतानां, प्रासादादि अवयवानां, संहतानाम् इत्युक्ते संहता इत्युक्ते संयुक्तानाम् इत्यर्थः। संघातः इति शब्दस्य को अर्थः? हन्ति धातोः सम् उपसर्गपूर्वकं, संहननम् इत्येव संघातः। संघातः इत्युक्ते संयोजनं, संयुक्तत्वम् इति। प्रासादादिसंहतानां, प्रासादादिषु एते संहताः भवन्ति स्तम्भकुड्यादयः। स्तम्भकुड्यादयः प्रासादभवने
संहताः भवन्ति, संयुक्ताः भवन्ति, तदवयवाः भवन्ति इत्यर्थः। संयुक्ताः भवन्ति इत्युक्ते तदवयवाः भवन्ति, दे फार्म् पार्ट् आफ् इट् ಎಂದರ್ಥ. प्रासादादि संहतानां स्वावयवैः, ते स्तम्भकुड्यादयः ये प्रासादादीनाम् अवयवाः सन्ति, ते अवयवैः स्वावयवैः असंहत परार्थत्वं, ते स्वावयवैः स्व अवयवैरेव प्रासादादीनां प्रासादादिभिः संयुक्ता भवन्ति. स्वावयवैरे అంటే అవయవైः इत्युक्ते अत्र अवयवमिति साधनं न, इत्थं भूते इति. इत्थं भूतं जानासि? ಟೀಕಾಕಾರೇಣ ಉಕ್ತಂ ಕಿಂ, ಸ್ವಾಮಿಗಳು ಹಾಗೆ ಹೇಳಿದ್ದಾರೆ, ನ ಜಾನಾಮಿ. ಅತ್ರ ಇತ್ತಂ ಭೂತೆ ತೃತೀಯ. ಪೆನ್ನೇ ಬರೆಯಲ್ಲಪ್ಪ, ಇದು ಏನು ಮಾಡಿದ್ರೆ ಕಷ್ಟ. ಎಷ್ಟು ಮಳೆ ಬಂದರೆ ಪೆನ್ನು ಬರೆಯಲ್ಲ. ಐ ಡೋಂಟ್ ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್. इत्थं भूते तृतीया. स्तम्भकुड्यादीनां प्रासादादि संहतानां संहत इति संयुक्तार्थं गृहाण. प्रासादादिषु संयुक्तानां, प्रासादादिगृहेषु स्तम्भकुड्यादयः संयुक्ताः भवन्ति, तेषां स्वावयवैः, स्वावयवैः इत्युक्ते प्रासादादि अवयवरूपेण इति. इत्थं भूतम् इत्युक्ते तत्तद् रूपेण, आस् दट्, अदागि ಎಂದರ್ಥ. अवयवैः असंहतपरार्थत्वं. कुड्यादीनां स्वावयवैः, स्वावयव इत्युक्ते कुड्यादि एव अवयवः. अत्र प्रासादादि संहतानां स्वावयवैः इत्युक्ते तत् कुड्यादयः एव, स्तम्भकुड्यादयः एव अवयवाः. तत्तत् अवयवरूपेण, सावयवैः इत्युक्ते तत्तत् अवयवरूपेण असंहतपरार्थत्वम्. असंहतं यो यजमानी अस्ति, यजमानः गृहस्वामी, यजमान इत्युक्ते स्वामी, यो असंहतः प्रसादादीनां स्वामी अस्ति, तदर्थमेव भवति. स्तम्भकुड्यादीनां व्यवहारः कार्यं स्वाम्यर्थमेव भवति. असंहतपरः, असंहतपर इत्युक्ते प्रासादादिषु असंयुक्तः तद् अतीतः स्वतन्त्रः इति. असंहतः इत्युक्ते प्रासादादिषु अवयवभूतेन यो न तिष्ठति, किन्तु अवयवात् अतिरिच्य वर्तते. अवयवैः असंहतः. ओ इत्थं भूते तृतीया इति गृहीतुं शक्यते, अथवा सामान्यमपि शक्यते. अवयवैरसंहतः, ಅವಯವೈಃ ಸಾಮಾನ್ಯವೇ ತಗೊಳ್ಳಬಹುದು. ಇನ್ನು ಏನದು ಇತ್ತಂ ಭೂತನೂ ಬೇಡ, ಸಾಮಾನ್ಯ ತಗೊಂಡ್ರೆ ಸಾಕು. ಅಂದರೆ ಅದು ತೃತೀಯ ವಿಭಕ್ತಿಗೆ ಇತ್ತಂ ಭೂತ ಬೇಕು. ಏಕೆಂದರೆ ಅವಯವೈಃ ಅಸಂಹತಃ ಅಂದರೆ ಅವಯವಗಳಿಂದ ಸೇರಿಕೊಂಡದವನು ಅಸಂಯುಕ್ತಃ. ಪ್ರಾಸಾದಕುಡ್ಯಾದಯಃ ಸ್ತಂಭಕುಡ್ಯಾದಯಃ ಪ್ರಾಸಾದೇ ಸಂಯುಕ್ತಾಃ, ಕಿಂತು ಅಯಂ ತು ಆತ್ಮ ಸ್ವಕೀಯ ಅವಯವೈಃ ಅಸಂಹತಃ. ಅಥವಾ ಉಭಯಮಪಿ ಗ್ರಹೀತುಂ ಶಕ್ಯತೆ. ಅವಯವರೂಪೇಣ ಅಸಂಹತಃ ಅಥವಾ ಅವಯವೇಭ್ಯಃ ಅಸಂಹತಃ. ಅವಯವರೂಪೇಣ ಅಸಂಹತಃ ಅಸಂಯುಕ್ತಃ ಸ್ವತಂತ್ರಃ. ಅಸಂಯುಕ್ತಃ ಪರಃ. ಪರಃ ಇತ್ಯುಕ್ತೆ ಅವಯವೇಭ್ಯಃ ಅತೀತಃ. ತದರ್ಥಂ ಆತ್ಮಾರ್ಥಮೇವ ಕುಡ್ಯಾದಯೋ ಭವಂತಿ.
सी स्तम्भकुड्यादयः यद्यपि प्रासादस्य अवयवाः भवन्ति, प्रासादस्य अवयवरूपेण कार्यं कुर्वन्ति, किन्तु प्रासादार्थं न कुर्वन्ति, न आत्मार्थं वा कुर्वन्ति। सी स्तम्भः स्तम्भार्थं न जीवति, कुड्यं कुड्यार्थं न जीवति, न वा प्रासादार्थं जीवति, किन्तु प्रासादस्वाम्यर्थं कुड्यं वा स्तम्भं वा जीवति। कुड्यं वा स्तम्भो वा कुड्यं वा किमर्थं जीवति? आत्मार्थं न जीवति, किन्तु आत्मातिरिक्तस्वाम्यर्थं जीवति। कः स्वामी? यो प्रासादस्य अवयवो न भवति, स्वावयवैः असंहतः भवति। स्वावयवैः असंहतः इत्युक्ते हू इस् नाट् ए पार्ट् आफ् अवयवा इत्यर्थ। वन् हू इस् असंहतः ಅಂದರೆ वन् हू इस् डिफ्रेण्ट् फ्रम् अवयवास् इति। स्वावयवैः असंहतः मीन्स् वन् हू इस् डिफ्रेण्ट् फ्रम् इति। ಇಲ್ಲಿ ಪಂಚಮಿ ಅರ್ಥः ಗ್ರಾಹ್ಯः। स्वावयवैः असंहतः, हू इस् नाट् कनेक्टेड् वित् द अवयवास्। स्वावयवैः असंहतः, हू इस् नाट् कनेक्टेड् वित् अवयवास्। स्वावयवैः असंयुक्तः, अत एव असंयुक्तत्वात् परः, अतीतः, स्वतन्त्रः। तदर्थमेव स्तम्भकुड्यादीनां व्यापारो यथा भवति तथा वागादीनां व्यापारः आत्मार्थं तद्वत् इति। तद्वत् उच्यते। तद्वत् वागादीनां व्यापारः आत्मार्थमेव भवति इति। तत्र विषयो नास्ति, विषयः सुपरिचितः सुविदितः एव विषयः। सुप्रसिद्धः, सुविदितः इत्युक्ते सुप्रसिद्धः, वेदान्तेषु सुप्रसिद्धः। संघातानां परार्थत्वम् आत्मा एव। आत्मा देहस्य स्वामी, देहादिसंघातस्य स्वामी, स्वतन्त्रः, देहादिसंघातव्यापाराणां फलभोक्ता इति सुप्रसिद्धः एव विषयः। अत्र किञ्चित् शब्दान्तरैर्वर्ण्यते तावदेव। शब्दान्तरैर्विवृ अत एव आत्मा विचारयति कोऽहं। यदि संघातः मद्विना स्थातुं शक्नोति चेत् कोऽहम्? अहं स्वामी न भवामि किम्? अहं स्वामी न भवामि किम्? अयं संघातः स्वतन्त्रमेव कार्यं कर्तुम् इच्छति, शक्नोति किं? न, स्वयं कार्यं कर्तुं न इच्छति, न शक्नोति। आत्मार्थमेव मदर्थमेव कर्तुं शक्नोति। अहमेव सस्वामी, अहमेव सस्वामी इति निश्चयं करोति। अनेन अस्य अर्थः अहं तथा स्वामी अस्मि, तत् स्वामी भवितुमिच्छामि, स्वामीरूपेण देहं प्रवेष्टुमिच्छामि। देहं प्रविश्य समयो जातः, देहं प्रविश्य अहं तत् संघातस्य स्वामीरूपेण स्वामी भूत्वा स्थातुमिच्छामि। स्वामित्वेन इत्थम्भूते तृतीया, स्वामित्वेन स्थातुमिच्छामि इति प्रविशति इति अनन्तरभाष्यवाक्ये अस्ति। एवम् ईक्षित्वा तत्कतरेण प्रपद्य इति। केन मार्गेण अहं शरीरं प्रविशामि इति विचार्य तत् शरीरं प्रविशति। आदौ अहं स्वामी भवामि इति चिन्तयित्वा तत् शरीरं प्रविशति इति तात्पर्यम्। ओम शांति शांति शांति। ओम।